चातुर्वर्त्याय च कल्याय च नमः श्लोक्याय चावधान्याय च नमो अन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः चाशरथाय च नमः शूराय चावभिन्दते च नमो वर्मिणे च वरोधिने च नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय दाहनन्याय च नमो धृष्णवे च प्रमृगाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च गतिमते च नमस्तीक्ष्णेषवेदायुधने च नमः आयुधाय च धन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीत्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैषन्ताय च नमः कूप्याय च भट्याय च नमो हर्याय च वर्त्याय च नमो मेघ्याय च विद्युत्याय च नमः ईत्र्याय च सप्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुपाय च हर हर नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः तार्याय च लाद्याय च नमः षष्प्याय च फेण्याय च नमः सिकत्याय च प्रवाह्याय च। ॐ सोमवाय तस्य राज्यमाधत्ते यो राजासन् राज्यो भासो मे नेजते देवसुवामेतानि हवीगुंषि भवन्ति एतावन्तो वै देवानागुं सवाः त एवास्मै सवान् प्रयच्छन्ति त एनं पुनस्वन्ते राज्याय देवसो राजा भवति। महागणपते नमः। आनन्दकर्पूरनीराजनं सन्दर्शयामि।